महालक्ष्मी अष्टकं नमस्ते स्तु महामाये श्रीपीठे सुरपूजिते शङ्खचक्रागदाहस्ते महालक्ष्मी नमोस्तु ते नमस्ते गरुडारूढे ढोलासुरभयङ्करि सर्वपापहरे देवी महालक्ष्मी नमोस्तु ते सर्वज्ञे सर्ववरदे सर्वदुष्टभयङ्करि स्वरदुःखहरे देवी महालक्ष्मी नमोस्तु ते सिद्धिबुद्धिप्रदे देवि भुक्ते मुक्तिप्रदायिनि मन्त्रमूर्ते सदा देवी महालक्ष्मी नमोस्तु ते आत्यन्तरहिते देवी आदिशक्तिमहेश्वरि योगज्ञे योगसम्भूते महालक्ष्मी नमस्तु ते महारौद्रे महाशक्तिमहोदरे महापाप हरे देवी महालक्ष्मी नमोस्त देवी देंी पर्रह्मस्वरूपिनी परमेशी जगन्माता महालक्ष्मी नमोस्तुते श्वेतांबरधारे देवी नानालंकर भूषिते जगस्ति जगन्माता महालक्ष्मी नमोस्तुते महालक्ष्मी अष्टकस्तोत्रं ये पटेत् भक्तमन्नरा सर्वसिद्धिममाप्नोति राज्यं प्राप्नोति सर्वदा एककाले पटे नित्यं महापापविनाशनं द्विकाले पटे नित्यं धनधान्यसमन्वितः त्रिकाले पटे नित्यं महाशत्रुविनाशनम् महालक्ष्मीर्भे नित्यं प्रसन्नवरदा शुभा इति श्रीमहालक्ष्मी अष्टकं सम्पूर्णम्